जितं जितं ते जितयज्ञभावना त्रयीं तनुं स्वां परिधुन्वते नमः। यद्रोमगर्तेषु निनिल्युरध्वरा तस्मै नमः कारणसूकराय ते। रूपं तवैतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकम्। छन्दांसि यस्य त्वचि बहिर्रोमस्वाज्यं दृशि त्वङ्घ्रिषु चातुर्होत्रम्। सृक्तुण्डाश्रीत्सुव ईशनासयोरिडोदरे चमसा कर्णरन्ध्रे। प्राशित्रमास्ये ग्रसने ग्रहास्तु ते यच्चर्वणं ते भगवन्नग्निहोत्रम्। दीक्षानुजन्मोप।